ॐ श्रीमात्रे नमः। श्री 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 वज्राल सुंकुलम्म देवी अष्टोत्तरशतनामावळि। ॐ श्री सुंकुलम्म देव्यै नमः। ॐ सर्वसुमङ्गलिने नमः। ॐ श्री सुन्दररूपिणे नमः। ॐ सर्वशुभङ्कर्यै नमः। ॐ सर्वलोकेशायै नमः। ॐ सर्वकर्मफलप्रदायै नमः। ॐ सर्वकालसुमङ्गल्यै नमः। ॐ सर्वालङ्कृतभूषिणे नमः। ॐ सर्वाङ्गसुन्दरिणे नमः। ॐ सुप्रकाशाय नमः। ॐ सुखासीनायै नमः। ॐ सर्वात्मिकायै नमः। ॐ सौम्यायै नमः। ॐ सुरासुरनमस्कृतायै नमः। ॐ सर्वदेवस्तुतायै नमः। ॐ सर्वहितायै नमः। ॐ सर्वसौभाग्यदायिन्यै नमः। ॐ सर्वमङ्गलायै नमः। ॐ चिदम्बरशरीरिण्यै नमः। ॐ श्रीचक्रवासिन्यै नमः। ॐ चण्डिकायै नमः। ॐ चामुण्डायै नमः। ॐ चतुर्भुजायै नमः। ॐ चतुर्वर्णफलप्रदायै नमः। ॐ चतुराननसाम्राज्ञै नमः। ॐ चन्द्रार्धमस्तकायै नमः। ॐ चन्द्रसूर्याग्निलोचनायै नमः। ॐ चिद्विलासिन्यै नमः। ॐ नित्यमङ्गलरूपिण्यै नमः। ॐ नित्यवैभवायै नमः। ॐ निम्नगायै नमः। ॐ निम्बवृक्षनिलयायै नमः। ॐ निशाचरग्रामसंरक्षिण्यै नमः। ॐ नित्यायै नमः। ॐ।